शिवाय। ॐ वन्दे देव उमापति सुरगुरो वन्दे जगत्कारणं वन्दे पन्नगभूषणं मृगधरं वन्दे पशूनां पतिं वन्दे सूर्य शशाङ्क वह्निनयनं वन्दे मुकुन्द प्रियं वन्दे भक्तजनाश्रयं च वरदं वन्दे शिवं शङ्करं वन्दे महेशं सुरसिद्धसेवितं भक्तैः सदा पूजितं पादपद्मं ब्रह्मेन्द्र विष्णु प्रमुखैश्च वन्दितौ ध्यायेतं सदा कामदुघं प्रसन्नं शान्तं पद्मासनस्थं शशधरमुकुटं पञ्चवक्त्र त्रिनेत्रं शूलं वज्रं च खड्गं परशुमभयदं दक्षिणाङ्गे वहन्तं नागं पाशं च घण्टा डमरुकसहितं शाङ्कुशं वामभागे नानालङ्कारयुक्तं स्फटिकमणिनिभं पार्वतीशं नमामि। मन्दारमाला परिशोभितायै कपालमालाङ्कितशेखराय दिव्याम्बरायै च दिगम्बराय नमः शिवायै च नमः शिवाय नमः शिवायै च नमः शिवाय। ॐ नमः शम्भवाय च मयो भवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय शिवतराय च। ॐ नमः शिवाय नमः।